रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु यद्रुद्राय प्रचेतसे मे दृष्टमायतव्यसे वोचे मशन्तमघुम् हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् कुर्मारुकमिव बन्धनान् वृत्तार्मुक्षेयमामृतात् एषते रुद्रभागस्तञ्जुषस्वते नाभसेन परोमोजभतोति शवतथम् वापिनाकहस्तकृत्तिवासाः सर्वम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतय उमापतये पशुपतये नमो नमः सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेताति भवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो यो रुद्रो अग्नौ यो अप्सु यवोषधेषु यो रुद्रो विश्वभुवनानिवेश तस्मै रुद्राय नमो अस्तु यस्मात् परम् न परमस्ति किम् विद्यस्मान्नाडीयो न ज्ञायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवि तिष्ठत्येकस्तेनेदम् पूर्णम् पुरुषेण सर्वम् तमुष्टु हि यस्विषु सुतम् वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशो मनसाय रुद्रम् नमोभिर्देवमसुरन्दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजो जगुम् शिवाभिमर्शनः एते सहस्रमयुतम् पाशा मृत्यो मर्त्याजहन्तवे तान् यज्ञस्य मायजा सर्वादपयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो हरिः ॐ